प्रधानमंत्री नरेंद्र मोदी अद्य स्वीय संसदीय क्षेत्रस्य वाराणस्याः यात्रायामस्ति। रुद्राक्ष इत्यस्य अन्ताराष्ट्रीय सम्मेलन केन्द्रस्य बनारस हिंदू विश्वविद्यालये 100 रुग्णशय्या संवलितं चिकित्सकीय समेत्यं 15 कोटि रूप्यकात्मिकायाः नैकाः परियोजनाः उद्घाटयिष्यन्ते। नैकासां परियोजनानां शिलान्यासं च विधास्यते। देशस्य कतिचित् भागेषु कोविड संक्रमणस्य नियमानाम् उल्लङ्घनम् आलक्ष्य प्रशासनस्य काठोर्यं। केन्द्रीय गृहमन्त्रालयेन राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च प्रदत्ताः महत्त्वपूर्ण दिङ्निर्देशाः। केन्द्रीय स्वास्थ्यमन्त्रिणा कोविड सूच्यौषधस्य उपलब्धता सम्बद्ध मिथ्यावादस्य कृतं खण्डनं। राज्यानि सूच्यौषधस्य आपूर्ति आधारेण योजनाः निर्मातुं परामर्शः। केन्द्रीय मंत्रिमंडलेन प्रशासनिक कार्मिकेभ्यः निवृत्तिवेतनस्य महार्गदेयं वरिवर्धितम्। 11% वर्धनम्। 17तः 28% जातं महार्गदेयवेतनम्। मंत्रिमंडलेन विशेष पशुधन क्षेत्रे अपि पुटकस्य क्रियान्वयनाय अपि अनुमतम्। राष्ट्रीय आयुष्मान अभियानस्य अपि 26-2000 मार्च मासं यावत् वर्धनम्। विदेश व्यवहार मंत्री डॉक्टर सुब्रमण्यम जयशंकरः दुशांबे इत्यत्र संघाई सहयोग संघटनस्य उपवेशनम् अतिरिच्य स्वीय चीनदेशीय समकक्षेण वांग यी इत्यनेन साकं समाचरितवान् संवादः। एकहोरात्मके संवादे प्रोक्तं वास्तविक नियंत्रण सीम्नः एकपक्षीय परिवर्तनं नैव स्वीकृतमस्ति। परस्पर संबंधानां दृढीकरणाय सीम्नि शान्तिः आवश्यकी। कौशल भारत अभियानम् अद्य 6 वर्षाणि सम्पूरयति। केन्द्र प्रशासनेन अस्य शताब्दस्य 15 वर्षे विश्व युव कौशल दिवसावसरे प्रारब्धमासीत् इदम् अभियानम्। बृहन्मात्रायां युवकेभ्यः उपयोगी कौशल प्रदानं वर्तते अस्य उद्देश्यम्। प्रधानमन्त्री अस्मिन् अवसरे युवकैः समं संवादं समाचरिष्यते। अपि च अफगान तालिबान इत्यनेन पाकिस्तान सीमक्षेत्रे स्वीय नियन्त्रणे स्थापितः तालिबान द्वारा स्वीकृतम् इदं क्षेत्रं पाकिस्तानीय नौपत्तनं निकषा वर्तते। घटनानन्तरं पाकिस्तानम् एकः भागः पिहितवान् अस्ति। अभिवादये। अयमहं संजय दत्त सतीः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य स्वीयाम् एकदिवसीयां वाराणसी यात्रां विधास्यति। स्वीय संसदीय क्षेत्रस्य वाराणस्याः जनसामान्येभ्यः प्रधानमन्त्री विभिन्नानि उपायनानि उपायनीकरिष्यति। याः परियोजनाः प्रधानमन्त्री लोकाय अर्पयिष्यति तासु महत्वास्पदं भजन्ते वाराणसी विकास गोदोलियायाम् एकं बहुस्तरीयं यानस्थापन सौविध्यं, गंगानद्यां पर्यटन विकासाय नौका परियोजना, अपि च वाराणसी गाजीपुर इत्यनयोर्मध्ये पंक्तित्रय संवलितं यानमार्ग सेतुः इत्येतयः योजनाः समेत्य विभिन्न सार्वजनिक परियोजनानां कार्याणां समुद्घाटनं सम्मिलितं वर्तते। अस्मिन् अवधौ 44,700 कोटि मूल्यात्मिकानां परियोजनानाम् उद्घाटनं विधास्यते। प्रधानमंत्री प्रायः 39,800 कोटि रूप्यकात्मिकानां नैकासां परियोजनानाम् अथ च सार्वजनिक कार्याणाम् आधारशिलां संस्थापयिष्यते। येषु सेंटर फॉर स्किल एंड टेक्निकल सपोर्ट ऑफ सेंट्रल इंस्टीट्यूट ऑफ पेट्रोकेमिकल इंजीनियरिंग एंड टेक्नोलॉजी जल जीवन अभियानान्तर्गतं 43,100 ग्रामीण परियोजनाः, कारखियायाम् इत्यत्र सामान्य एवं शाकान्येभ्यः एकीकृत गृहं सम्मिलितानि सन्ति। प्रधानमन्त्रिणः स्वीय संसदीय यात्रार्थं सर्वविध सज्जताः सन्ति सम्पूरिताः। सुदृढ़ व्यवस्थाश्च सुदृढीकृताः सन्ति। प्रधानमंत्री अन्ताराष्ट्रीय जापान साहाय्येन विनिर्मितस्य एकस्य अन्ताराष्ट्रीय सम्मेलनस्य केन्द्रस्य रुद्राक्ष इत्यस्य उद्घाटनं करिष्यति। रुद्राक्ष इत्याख्ये अन्ताराष्ट्रीय सम्मेलने 1200 जनानाम् उपवेशनाय व्यवस्था अस्ति।
अस्य भवनस्य परिकल्पना अस्य शताब्दस्य 15 वर्षे दिसम्बर मासस्य 13 दिने तत्कालीन जापानदेशीय प्रधानमन्त्रिणा शिंजो आबे अपि च प्रधानमन्त्रिणा नरेन्द्रमोदिना एकस्याः यात्रावधौ समुद्घुष्टा आसीत्। 18-2000 अस्य केन्द्रस्य शिलान्यासः विहितः आसीत्। अस्मिन् वर्षे इदं निर्मीय पूर्णतया सुसज्जितम् अस्ति। रुद्राक्ष इत्यस्मिन् सम्मेलनकेन्द्रे अस्मिन् अन्ताराष्ट्रियं सम्मेलनं, सङ्गीतपरामर्शायोजनं, प्रदर्शिन्यः, चलच्चित्रमहोत्सवः, वाणिज्यमेलकं चेति आयोजयितुं शक्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी मालदीव गणराज्यस्य राष्ट्रपतिना इब्राहिम मोहम्मद सोलिह इत्यनेन साकं दूरभाषमाध्यमेन चर्चयत्। प्रधानमन्त्रिणा सोलिह इत्यमुना कोविड इति वैश्विकसङ्क्रमणं विरुध्य प्रवर्तिते संघर्षे भारतस्य सहयोगाय समर्थनाय च प्रधानमन्त्रिणे मोदिने धन्यवादः विज्ञापितः। उभाभ्याम् अपि नेतृभ्यां मालदीवदेशे भारतीयसहयोगेन प्रवर्तमानानां परियोजनानां प्रगति समीक्षा कृता। अपि च कोविड संक्रमणकाले एतासां परियोजनानां कार्यान्वयनस्य तीव्रताम् आलक्ष्य सन्तोषः अपि अभिव्यक्तः। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् मालदीवदेशः भारतस्य प्रतिवेशिराष्ट्रं प्रथमम् इति नीतेः अपि च क्षेत्रस्य सर्वविधसुरक्षादृशा सामुद्रिकदूरदृष्टेश्च केन्द्रीयस्तम्भत्वेन विराजते। प्रधानमन्त्री नरेन्द्र मोदी मालदीवदेशस्य विदेशमन्त्रिणः अब्दुल्ला शाहिद इत्यस्य संयुक्तराष्ट्रमहासभायाः अध्यक्षत्वेन निर्वाचनाय राष्ट्रपतये सोलिह इत्यस्मै वर्धापनानि प्रायच्छत्। नेतृद्वयोर्मध्ये दूरभाषमाध्यमेन सम्पद्यमान वार्तया तयोः द्विपक्षीयसम्बन्धानां समग्रस्थितिम् अभिज्ञातुम्, उभयोर्देशयोर्मध्ये प्रचाल्यमानसहयोगम् अथ च मार्गदर्शनं प्रदातुं समुचितोऽवसरः प्रकल्पितः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्यश्रव्य इति अन्तर्जालीय माध्यमेन गुजरात राज्ये नैकासां परियोजनानां शुभारम्भं कुर्वता इमाः राष्ट्राय अर्पयिष्यति। प्रधानमन्त्री कार्यक्रमावधौ गुजरातस्य वैज्ञानिकनगरे एक्वेटिक्स एंड रोबोटिक्स गैलरी अथ च नेचर पार्क इत्यनयोः अपि शुभारम्भं करिष्यति। रेलपरियोजनासु अभिनवं पुनर्विकसित गांधी कैपिटल रेलवे स्थानकं, गेज परिवर्तित सह विद्युतीकृत महेसाणा वरेथा प्रणालिका अथ च नवविद्युतीकृत सुरेन्द्रनगर पिपावाह खंडः सम्मिलितः अस्ति। प्रधानमंत्री मोदी गांधीनगर कैपिटल वाराणसी सुपरफास्ट मेमू सेवा रेलयानानि अपि इत्येताभ्यां द्वाभ्यां रेलसेवाभ्याम् अपि हरित ध्वज प्रदर्शनपूर्वकं गमनाय अनुमतिं प्रदास्यति। देशे विगत कतिपय कालात् कोरोना प्रकरणेषु नैयून्यं दृश्यते। सहैव द्वितीयलहरीक्रमे स्थितिः अपि कथञ्चित् भद्रायते। परम् अत्रान्तरे जनाः कोविड नियमानाम् आचरणे याः अनवधानताः कुर्वन्ति, अनेन स्थितिः पुनः गभीरा भवति। बृहदापणकेन्द्राणां, पर्यटनस्थलानां च यानि चित्राणि दरीदृश्यन्ते, तैः सङ्कटस्य स्थितिः पुनः आयाति। बुधवासरे केन्द्रीय गृहमन्त्रालयः राज्यानि, केन्द्रशासितप्रदेशान् च प्रति एकं पत्रं प्रेषितवान्, यस्मिन् लिखितं यत् राज्येषु कोविड-19 इति सम्बद्धानां दिग्निर्देशानां पालनम् अवश्यमेव भवेत् इति। केन्द्रीय स्वास्थ्यमन्त्रिणा मनसुख माण्डविया वर्येण सूच्यौषधस्य उपलब्धतायाः विषये विभिन्नभ्रमाणां निवारणं कृतं। तेनोक्तं यत् देशे पर्याप्तमात्रायां सूच्यौषधानि उपलब्धानि सन्ति। केचन जनाः निरर्थकं भ्रमं प्रसारयन्तः सन्ति। देशे विभिन्नराज्येषु प्रतिदिनं कोरोना इति प्रकरणानां संख्या 40 सहस्राणि सन्ति। राष्ट्रव्यापी सूच्यौषधप्रयोगाभियानस्य अन्तर्गते 39 कोटिसंख्याकेभ्यः जनेभ्यः सूच्यौषधानि च प्रदत्तानि। अत्रान्तरे बुधवासरे केन्द्रीय गृहमन्त्रालयः राज्यानि, केन्द्रशासितप्रदेशान् च प्रति एकं पत्रं प्रेषितवान्, यस्मिन् लिखितं यत् राज्येषु कोविड-19 सम्बद्धानां दिग्निर्देशानां पालनम् अवश्यमेव भवेत्।
अस्मिन् एव सन्दर्भे केन्द्रीय गृहसचिवेन जनपदानाम् अधिकारिणः दिङ्निर्दिष्टाः यत् ते कोरोना प्रबन्धनाय आवश्यकोपायान् कुर्युः। ध्यानास्पदं तथ्यमिदं यत् देशे विगत कतिपयकालात् कोरोना प्रकरणेषु नैयून्यं दरीदृश्यते। सहैव द्वितीयलहरीक्रमे स्थितिः अपि कथञ्चित् भद्रायते। परं महाराष्ट्र, कर्णाटक, ओडिशा, तमिलनाडु, केरल राज्यानाम् 80 जनपदेषु कोरोना संक्रमणं पुनः प्रवर्धितं, येन स्थितिः अतीव गभीरा दरीदृश्यते। कोरोना विरुद्धं सूच्यौषध प्रयोगाभियानं भारते सततम् अस्ति तीव्रतरं जायमानं। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयानुसारि राष्ट्रव्यापिनः सूच्यौषध प्रयोगाभियानस्य अन्तर्गते देशे साम्प्रतं यावत् 39 कोटितः अपि अधिकसंख्याकाः जनाः सन्ति भूताः। सूच्यौषध प्रयोक्तारः 18तः 44 वयोवर्गीभ्यः 82.13 लक्षसंख्याकेभ्यः जनेभ्यः कोविड-19 सूच्यौषधस्य प्रथमा मात्रा प्रदत्ता। ध्यानास्पदं तथ्यमिदं यत् भारते विश्वस्य बृहत्तमं सूच्यौषधप्रयोगाभियानं प्रचलत् अस्ति। सूच्यौषधप्रयोगाभियानस्य 80-100तमे दिवसे 10,000,032 लक्षसंख्याकानि सूच्यौषधानि सन्ति प्रदत्तानि। सहैव 1800तः 44 वयोवर्गीभ्यः 19,12,00,000 कोटिसंख्याकेभ्यः जनेभ्यः सूच्यौषधम् इदं प्रदत्तम्। सूच्यौषधप्रयोगा शाम्बे नगरे शंघाई सहयोग संघटनस्य विदेशमन्त्रिणाम् उपवेशने भागं भजत् भारतस्य विदेशमन्त्री सुब्रह्मण्यम जयशंकरः चीनदेशस्य विदेशमन्त्रिणा वांग यी इत्यमुना सह मुख्योपवेशनात् पृथक् एकहोरात्मकम् उपवेशनं कृतवान्। उपवेशनेऽस्मिन् वास्तविक नियन्त्रण सीम्नि अर्थात् विषये चर्चा विहिता। विदेशमन्त्रिणा चीनदेशस्य विदेशमन्त्री समसूचयत् यत् वर्तमानस्थितिम् एकपक्षीय परिवर्तनं भारतं नैव स्वीकरिष्यति। विदेशमन्त्रिणा कथितं यत् सीम्नः समीपवर्ति क्षेत्रेषु शान्तिस्थापना आवश्यकी। विदेशमन्त्रिद्वयं वरिष्ठसैन्याधिकारिणाम् एकस्मै उपवेशनाय स्वानुमतिं प्रदत्तवन्तौ। प्रधानमन्त्रिणः नरेन्द्रमोदिनः आध्यक्षे बुधवासरे सम्पन्ने मन्त्रिमण्डलीयोपवेशने नैकाः महत्वपूर्णनिर्णयाः अभिस्वीकृताः। केन्द्रीयमन्त्रिमण्डलेन प्रशासकीयकार्मिकेभ्यः निवृत्तिवृत्तिवेतनं महार्घतादेयः प्रदातुं निर्णयः कृतः। सममेव वस्त्रनिर्यातं विवर्धयितुम् अपि च पशुपालननौव्यापारक्षेत्रे अपि निवेशं प्रोत्साहयितुं नैकाः निर्णयाः अभिस्वीकृताः। अफगानिस्ताने तालिबानस्य पक्षतः प्रवर्धमान आक्रमणानां मध्ये भारतेन तत्र शान्तिस्थापनार्थं त्रिसूत्रीया कार्यसूची प्रदत्ता। विदेशमन्त्रिणा डॉ सुब्रह्मण्यम जयशंकरेण तजाकिस्तानस्य राजधान्यां दुशाम्बे नगरे शंघाई सहयोग संघटनस्य देशानां विदेशमन्त्रिणाम् उपवेशने अफगानिस्तान सम्बद्धा एषा कार्यसूची प्रस्तुता। अस्याः मुख्योद्देश्यः अस्ति स्वतंत्र निष्पक्ष लोकतांत्रिक आतंकमुक्त अफगानिस्तानस्य निर्माणं। विदेशमन्त्रिणः अस्याः कार्यसूच्याः अन्यपक्षः अस्ति अफगानिस्ताने आतंकघटनाः हिंसाघटनाश्च शमनार्थं प्रशासनस्य नागरिकैः सह संवादस्य आरम्भः। दुशाम्बे नगरे शंघाई सहयोग संघटनस्य विदेशमन्त्रिणाम् उपवेशने भागं भजन् भारतस्य विदेशमन्त्री सुब्रह्मण्यम जयशंकरः चीनदेशस्य विदेशमन्त्रिणा वांग यी इत्यमुना सह मुख्योपवेशनात् पृथक् एकहोरात्मकम् उपवेशनं कृतवान्। उपवेशनेऽस्मिन् वास्तविक नियन्त्रणरेखायाः विषये चर्चा विहिता। विदेशमन्त्रिणा चीनदेशस्य विदेशमन्त्री संसूचितं यत् वर्तमानस्थितिषु एकपक्षीयपरिवर्तनं भारतं नैव स्वीकरिष्यति। विदेशमन्त्रिणा कथितं यत् सीम्नः समीपवर्ति क्षेत्रेषु शान्तिस्थापना आवश्यकी। विदेशमन्त्रिद्वयं वरिष्ठसैन्याधिकारिणाम् एकस्मै उपवेशनाय स्वानुमतिं प्रदत्तवन्तौ। वार्ता संस्करणमिदं सम्पद्यते अधुना। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।